श्रीऋणमोचक मंगलस्तोत्रम् मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रमंगारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृळमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। श्रीहनुमत्स्तोत्रम् नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवन विध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय ऋभुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रीतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहंगमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तितराय च
दक्षिणासा भास्कराय शतचन्द्रोदयात्मने कृत्या शतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञा पार्थ संग्राम शंखे संजय धारिणे भक्तान दिव्यवादेषु संग्रामे जयदायिने किल किला बुभुगोच्चार घोर शब्दकराय च सर्पाग्निव्याधिस्तंभ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महारणवशिलावद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादि चौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषे जंगमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तवपाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामानमवाप्नोति नात्र कार्या विचारण विभीषण कृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता। श्री हनुमद स्वरमाला स्तोत्रम् अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश समुद्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादि वर्णानाम् उच्चाराणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं
कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृळमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टु ददासि साम्राज्यं रुष्टु हर्षि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्री हनुमत्स्तोत्रम् नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय ऋभुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रेतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तितराय च दक्षिणासाभास्कराय शतचन्द्रोदयात्मने कृत्याशतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि
दिव्यभूतभयव्याधौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तवपाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामानमवाप्नोति नात्र कार्याविचारणा विभीषणकृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता। श्री हनुमद स्वरमाला स्तोत्रम् अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्य सदृशं बालम् अरुणोदय संभवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश समुद्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादि वर्णानाम् उच्चाराणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन
ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। श्री हनुमत्स्तोत्रम्। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय ऋभुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रेतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तितराय च दक्षिणासाभास्कराय शतचन्द्रोदयात्मने कृत्याशतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषेस्तावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तवपाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामानमवाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता। श्री हनुमद् स्वरमाला स्तोत्रम्
अञ्जनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश समुद्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगुत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चाराणाभिधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा श्री हनुमत्स्तोत्रम् नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय
राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवन विध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लंका प्रसाद भंजिने ज्वलत्कनकवर्णाय दीर्घलांगूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय ऋभुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रेतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यां रामभक्तितराय च दक्षिणासाभास्कराय शतचन्द्रोदयात्मने कृत्याशतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिस्तंभ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महारणवशिलावद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषेस्तावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तवपाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामानमवाप्नोति नात्र कार्या विचारण विभीषणकृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता। श्री हनुमद्स्वरमाला स्तोत्रम् अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश समुद्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा
मुहूर्तं कविमन्वयुः नमामि रामदूतां तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतां तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतां तं सर्वकार्यार्थसिद्धये रीलृत्यादि वर्णानाम् उच्चाराणाभिधायकं नमामि रामदूतां तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतां तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतां तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतां तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतां तं सर्वकार्यार्थसिद्धये मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा श्रीहनुमत्स्तोत्रम् नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय र्वुघ्नाय
भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रीतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यां रामभक्तितराय च दक्षिणासाभास्कराय शतचन्द्रोदयात्मने कृत्याशतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिस्तंभ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषेस्तावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तवपाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामानमवाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता श्री हनुमद्स्वरमाला स्तोत्रम् अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसमुद्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादि वर्णानाम् उच्चाराणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रि समानीत दिव्यौषधि समन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृळमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्रीहनुमत्स्तोत्रम् नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय ऋभुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रीतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षो भूतवधार्थिने
करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहंगमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यां रामभक्तितराय च दक्षिणासाभास्कराय शतचन्द्रोदयात्मने कृत्याशतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसंग्राम शंखे संजयधारिणे भक्तान् दिव्यवादेषु संग्रामे जयदायिने किल किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिस्तंभ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादि चौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तवपाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामानमवाप्नोति नात्र कार्या विचारण विभीषणकृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता। श्री हनुमद्स्वरमाला स्तोत्रम् अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश समुद्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चाराणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक
वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृळमासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टु ददासि साम्राज्यं रुष्टु हर्षि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा श्रीहनुमत्स्तोत्रम् नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय ऋभुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रेतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तितराय च दक्षिणासाभास्कराय शतचन्द्रोदयात्मने कृत्याशतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिस्तम्भ कारिणे वनचारिणे सदा वनफलाहार
संतृप्ताय विशेषतः महार्णवशिलावद्ध सेतुबन्धाय ते नमः। वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादि चौरेभ्यः स्तोत्रपाठात् भयं नहि। दिव्ये भूतभये व्याधौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत् स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामानमवाप्नोति नात्र कार्या विचारणा विभीषण कृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता। श्री हनुमद स्वरमाला स्तोत्रम् अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये आदित्य सदृशं बालम् अरुणोदय संभवम् नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणम् नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये ईश्वरांश समुद्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये रीलृत्यादि वर्णानाम् उच्चाराणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये औषधाद्रि समानीत दिव्यौषधि समन्वितं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये औत्सुक्यमात्र कालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशय ऋणरोगादि दारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा
अतिवक्रदुराराध्य भोक्तमुक्तः जितात्मनः तुष्टु ददासि साम्राज्यं रुष्टु हर्षि तत्क्षणात् विरञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। श्री हनुमत्स्तोत्रम्। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रे जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय ऋभुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैनबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणिककारिणे परप्रेतितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकदक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय धूम्रशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यां रामभक्तितराय च दक्षिणासाभास्कराय शतचन्द्रोदयात्मने कृत्याशतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल किलाबुभुगोच्चार घोरशब्दकराय च सर्पाग्निव्याधिस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विशेषतावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्पल्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तवपाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् मवाप्नोति नात्र कार्या विचारणा
विभीषणकृतं स्तोत्रं ताक्षरेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिता। श्री हनुमद्स्वरमाला स्तोत्रम् अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरांश समुद्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृगमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। रीलृत्यादि वर्णानाम् उच्चाराणाविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये।